श्री गणेशाय नमः, श्री उमा महेश्वराभ्यां नमः, श्री गुरवे नमः, श्री भैरवाय नमः, श्री देवी उवाच। भगवन् सर्ववेत्तात्वं देवानां प्रीतिदायकं भैरवं कवचं ब्रूहि यदि चास्ति कृपामयी प्राणतयागं करिष्यामि यदि नो कथयिष्यसि। सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः। इत्थं देव्या वच श्रुत्वा रहस्यादि स्वयं प्रभुः उवाच दम्मजनं तत्र देवदेवो महेश्वरः। ईश्वर उवाच बाटुकं कवचं दिव्यं शृणु मत्प्राणवल्लभे चंडिका तत्र सर्वस्वं बटुकस्य विशेषतः। तत्र मंत्राद्यक्षरं तु वासुदेवस्वरूपकं शंखं वर्णद्वजो ब्रह्मा बटुकश्चंद्रशेखरः। आपदुद्धारणो देवो भैरवः परिकीर्तितः। प्रवक्ष्यामि समासेन चतुर्वर्ग प्रसिद्धये प्रणवः कामदं विद्या लज्जा बीजं च सिद्धदं बटुकायेति विज्ञेयं महापातकनाशनं पापदुद्धारणायेति तवापदुद्धारणं नृणां। कुरुद्वयं महेशाणि मोहने परिकीर्तितं बटुकाय महेशाणि स्तंभने परिकीर्तितं लज्जावीदं तथा विद्यान् भुक्तिदं परिकीर्तितं। द्वाविंशत्यक्षरो मंत्र क्रमणेन जगदीश्वरी। ओम ह्रीं बटुकाय आपदुद्धारणाय कुरु कुरु बटुकाय ह्रीं। ओम अस्य श्री बटुक भैरव ब्रह्म कवचस्य भैरवर्षिः अनुष्टुप् छन्दः। श्री बटुक भैरवो देवता मम श्री बटुक भैरव प्रसाद सिद्धरथे जपे विनियोगः। ओम पातु नित्यं शिरसा पातु ह्रीं कंठदेशके बटुकाय पातु नाभो चापदुद्धरणाय च। कुरुद्वयं लिंगमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहुर्युगलमेव च। षडंगसहितो देवो नित्यं रक्षतु भैरवः। ओम ह्रीं बटुकाय सततं सर्वांगं मम सर्वदा। ओम ह्रीं पादो महाकाल पातु वीरासनो हृदि। ओम ह्रीं कालशिरः पातु कंठदेशे तु भैरवः। गणराट पातु जिह्वाया मष्टाभे शक्तिभिः सह। ओम ह्रीं दंडपाणिर्गुह्यमूले भैरवी सहितस्तथा। ओम ह्रीं विश्वनाथ सदा पातु सर्वांगं मम सर्वदा। ओम ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चंडिका। असिताङ्गशरः पातु ललाटं मृरुभैरवः। ओम ह्रीं चण्डभैरवः पातु वक्त्रं कंठं श्रीक्रोधभैरवः। उन्मतभैरवः पातु हृदयं मम सर्वदा। ओम ह्रीं नाभिदेशे कपाली च लिंगे भीषणभैरवः। संहारभैरवः पातु मूलाधारं च सर्वदा। ओम ह्रीं बाह्ययुग्मं सदा पातु भैरवो मम केवलं। हंसबीजं पातु हृदि सोहं रक्षतु पादयोः। ओम ह्रीं प्राणापानो समानं च उदनं व्यानमेव च रक्षतु द्वारमूले च दशदिक्षु समन्ततः। ओम ह्रीं प्रणवं पातु सर्वांगं लज्जाबीजं महाभये। इति श्री ब्रह्म कवचं भैरवस्य प्रकीर्तितं चतुर्वर्गप्रतं नित्यं स्वयं देव प्रकाशितं। यः पठेत् शृणुयान् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं। य इदं कवचं देवी चिन्तयेन्मुखोद्दितं कोटिजं मार्जनं पापं तस्य नश्यति तत्क्षणात्। जलमध्ये अग्निमध्ये वा दुर्गृहे शत्रुसंकटे कवचस्मरणाद् देवी सर्वत्र विजयी भवेत्। भक्तियुक्तेन मनसा मनसं पूजयेद्यति कामतुल्यस्तु नारीणां रिपूनां च यमोपमः। तस्य पादाम्बुजं द्वन्द्वं
राज्ञां मुकुटभूषणं तस्य भूतिं विलोक्येव कुबेरोपि तिरस्कृतः यस्य विज्ञानमात्रेण मंत्रसिद्धिर्न संशयः इदं कवचमाज्ञात्वा यो जपेत् बटुकं नरः न चाप्नोति फलं तस्य परं नरकमाप्नुयात् मन्मन्तरत्रयं स्थित्वा तीर्युग्यो निषदाजते इह लोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कार्पण्यरहितायालं बकुटभक्तिरताय च यो परागे प्रदाता वै तस्य याति सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते कथितं देवी गोपिनेयं स्वयोनिवत इति श्रीरुद्रजामलोक्तं श्रीपटुकभैरवब्रह्मकवचं सम्पूर्णम्।